ॐ श्रौत्रार्हन्ति जणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते नामधातुप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षोडशः पाठः गतपाठः प्रवृत्तः। अस्मिन् षोडशे पाठे तत्र सर्वादौ तावत् मुण्डमिश्रश्लक्षणलवणव्रतवस्त्र हलकलकृततुस्तेभ्यो सूत्रस्थ उदाहरणानि अस्माभिः दृष्टानि। तत्र गते पाठे तावत् श्लक्षणं करोति श्लक्षणयति, लवणं करोति लवणयति, एवमेव व्रतं करोति वस्त्रं करोति हलं करोति कलं करोति, कृतं गृह्णाति, अपि च तूस्तानि विहन्ति इत्यादिषु अर्थेषु, नाम अर्थस्तु तत्र क्रियार्थ एव, क्रियार्थः सर्वत्र युक्तः एव भवति इति कृत्वा गृह्णाति अर्थात् ग्रहणं करोति, विहन्ति अर्थात् विहननं करोति। अतः एवं रीत्या तत्र अर्थकथनं मूले कृतं। ह्यः अस्मिन् सन्दर्भे ईषत् शङ्का जाता आसीत्, तस्य समाधानम् इत्थं चिन्तयामि। ततः तत्र हलकल इति अदन्तत्वेन मूले यद्दृश्यते तत्र विशेषः पठितः। नाम तत्र मूलतः शब्दः तु हलि इति भवति, हलि कलि तयोः अदन्तत्वमत्र विशेषप्रयोजनं पुरस्कृत्य तत्र निपात्यते। ततः पूर्वं कानिचन वार्तिकानि अपि, यथा व्रतात् भोजनतन्निवृत्तयोः पयशूद्रान्नं वा व्रतयति इति उदाहरणं दृष्टं। ततः वस्त्रात् समाच्छादने संवस्त्रयति इति उदाहरणं दृष्टं। ततः हल्यादिभ्यो ग्रहणे इति वार्तिकं पठितं। ततश्च हलिकल्योरदन्तत्वं च निपात्यते। हलिं कलिं वा गृह्णाति हलयति कलयति इति महद्धलं हलिः इति अपि तत्र अर्थकथनं कृतं। ततः उक्तं परत्वात् वृद्धौ सत्याम् अपि इष्टपदभावेन अगेव लुप्यते। अतः अग्लोपित्वात् तदेव उक्तमग्रे, अतः सन्वद्भावदीर्घौ नाम अग्लोपित्वात् अत्र सन्वद्भावः दीर्घश्च न भवति। अतः अजहलत् अचकलत् इत्येव लुङि भवति, न तु अजीहलत् अचीहलत् इति वा। कृतयति तूस्तयति इत्यपि पठितं। तूस्तन्नाम केशाः जटीभूताः केशाः इति केचन कथयन्ति, पापम् इति अपरे केचन कथयन्ति। ततः मूले उक्तं यत् सत्यापपाश इति सूत्रे एव प्रकृतसूत्रगताः मुण्डादयः पठितुं युक्ताः स्युः, तत्रैव पठनीयाः इति। ततः विशिष्टः विचारः आरब्धः। प्रातिपदिकात् धात्वर्थे इत्येव सिद्धे केषाञ्चित् ग्रहणं सापेक्षेभ्योऽपि निजर्थम्। अपेक्षासहिताः अथवा अपेक्षया सहिताः सापेक्षाः। कस्य अपेक्षा अथवा कीदृशी सा अपेक्षा इति अग्रे पठनीयम् अस्ति। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। न च अजहलत् अचकलत् इत्यत्र सन्वत्वाप्रवृत्तये अग्लोपित्वाय तयोरदन्तत्वमिति वाच्यम्। इकारलोपेऽपि अग्लोपित्वसिद्धेः इत्यतः आह परत्वादिति। इकारस्य णौ इष्टवत्वे टिलोपात् प्रागेव परत्वात् अचोण्यणिति वृद्धौ कृतायाम् ऐकारस्य इष्टवत्वात् टिलोपे अग्लोपित्वं न स्यात्।
इकारयोः अत्वे तु अकारस्य टिलोपात् प्राक् परत्वात् वृद्धौ सत्यामपि आकार एव इष्टवत्वात् लुप्यते इत्यर्थः। अत इति अग्लोपित्वात् सन्वत्वं दीर्घो लघो इति दीर्घश्च न इति अर्थः। कृतं गृह्णाति इति उपकारं स्वीकरोति इत्यर्थः। पठितुं युक्ता इति लाघवादेकसूत्रत्वं युक्तमित्यर्थः। केषाञ्चिदिति मुण्डादीनाम् इत्यर्थः। इति एतावत्पर्यन्तश्च व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे षोडशः पाठः नामधातुप्रकरणस्य आसीत्। अधुना तावत् अस्मत्क्रमे नामधातुप्रकरणस्यास्य 17 पाठः आरब्धो भवति। तत्र व्याख्यातारम् अनुसरन्तः अग्रे गच्छामः। किं कथयति? सापेक्षेभ्योऽपि इति तत्र मूलविचारः आरब्धः खलु। नाम प्रातिपदिकात् बहुलमिष्ठवच्च इति पूर्वं गणसूत्रं पठितमस्ति अस्माभिः। इत्येव सिद्धे केषाञ्चित् ग्रहणं सापेक्षेभ्योऽपि णिजर्थं। नाम प्रकृतसूत्रे केषाञ्चन ग्रहणं सापेक्षेभ्योऽपि णिच् भवतु तदर्थं वर्तते। तत्र व्याख्याता स्पष्टं करोति। अन्यथा णिजन्तस्य अस्य सनाद्यन्तवृत्तित्वात् विशेषणसापेक्षत्वे मुण्डादिभ्यः णिच् न भवेत्। तत्र सनाद्यन्तवृत्तित्वं भजते यत्पदं यः शब्दः वा सनाद्यन्तवृत्तौ वृत्तिकोटौ यः अन्तर्भवति तस्य विशेषणसापेक्षत्वं भवति। एवं खलु। मुण्डयति। कं मुण्डयति चेत् माणवकं मुण्डयति। तत्र माणवकरूपस्य अपेक्षा जायते, अपेक्षा भवति। एवं खलु। अपि च उच्यते णिच् न भवति। कुतः कथयति? सविशेषणानां वृत्तिनिषेधात् इति। तत्र एकः न्यायः अथवा नियमः। सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोगो न इति वर्तते। नाम प्रकृते नाम सविशेषणानां वृत्तिर्न वृत्तस्य च विशेषणयोगो न इत्येतस्य कः अर्थः? नाम यत् विशेषणयुक्तं भवति ततः वृत्तिर्न जायते। पञ्चवृत्तयः सन्ति खलु। एवं खलु। अपि च ये वृत्ताः वर्तन्ते तत्र विशेषणयोगो न भवति। एवं खलु। नाम तत्र मुण्डयति माणवकम् इत्यस्ति, मिश्रयति अन्नं, श्लक्षणयति वस्त्रं, लवणयति व्यञ्जनम् इत्यादिषु माणवकस्य, अन्नस्य, वस्त्रस्य, व्यञ्जनस्य च अपेक्षा काचित् वर्तते अर्थावगमनाय, अर्थबोधाय। एतादृशी अपेक्षा विशेषणसापेक्षत्वम् इत्युच्यते। सविशेषणानां वृत्तिनिषेधात् इत्युक्तं खलु। नाम सविशेषणाः ये भवन्ति शब्दाः तेषां वृत्तिर्न भवति। इदानीं मुण्डः कः? माणवकः। कर्तव्यः अस्ति। नाम तस्य मुण्डनं कर्तव्यं वर्तते। नाम अत्र मुण्डनक्रियायां विशेषणभूतः माणवकः अस्ति। अतः तस्य अपेक्षा जायते। तादृशसापेक्षत्वे सति वृत्तिः न भवति। तथा चेत् णिजादिप्रत्ययः अत्र उत्पन्नः न स्यात्। तदेव व्याख्याता कथयति। इह मुण्डादीनां पुनर्ग्रहणे तु तत्सामर्थ्यात् सापेक्षेभ्योऽपि मुण्डादिभ्यः णिच् सिद्ध्यति इत्यर्थः। स्पष्टं चेदं सुपात्मनः क्यच् इत्यत्र भाष्यकैयटयोः।
एवं खलु। अतः इदं मुण्डादीनां ग्रहणे प्रयोजनमत्र, केषाञ्चन ग्रहणे प्रयोजनमत्र भवति। परन्तु इदं प्रयोजनं तु सत्यापपाश इति एकमेव सूत्रे एकस्मिन्नेव सूत्रे कृते अपि इदं प्रयोजनं तु सिद्ध्यत्येव। एवं खलु। मुण्ड इति माणवकमिति कथयति। अत्र माणवकं मुण्डं करोति इत्यर्थे मुण्डशब्दस्य माणवकसापेक्षत्वेपि णिच् सिद्ध्यति। अन्यथा यदा प्रकरणादिना माणवकादिविशेषः ज्ञायते तदैव मुण्डयतीति णिच् स्यादिति भावः। प्रकरणादिना माणवकादिविशेषः ज्ञायते, एवं खलु, तदैव मुण्डयतीति णिच् प्रत्ययः स्यात्। सुपात्मनः केचित् सूत्रे भाष्ये मुण्डयति माणवकम् इत्यत्र गमकत्वान् णिच्। महान्तं पुत्रम् इच्छति इत्यादौ तु अगमकत्वात् न क्यच् इत्युक्तं। तत्तु पूर्वं पूर्वं प्रतिपादितमस्ति। प्रपञ्चार्थमेव मुण्डादिग्रहणमिति शब्देन्दुशेखरे स्थितं। न मुण्डादिग्रहणं प्रकृते प्रपञ्चार्थमेव अस्ति। न सिद्धान्तस्य प्रवञ्चनार्थम्। अन्यथा एतद्विनापि एतादृशाः प्रयोगाः युक्त्यन्तरेणापि सिद्धिं गच्छन्ति। अथवा अस्य सिद्धान्तस्य प्रपञ्चनाय नाम सापेक्षेभ्योऽपि णिच् भवतु एतदर्थम्। सापेक्षेभ्यः वृत्तिः न भवति इति नियमः अस्ति, तस्य अन्यत्र प्रयोजनमस्ति। तेन अन्यत्र नियमनं क्रियते, नाम सर्वत्र सापेक्षेभ्यः वृत्तिः न भवति, परन्तु क्वचित् सापेक्षेभ्यः अपि वृत्तिः नाम प्रकृते णिच् प्रत्ययरूपा वृत्तिः या वर्तते तस्याः वृत्तेः क्वचित् प्रवर्तनं भवतु, सा प्रवर्तेत एषा वृत्तिः णिजाख्या वृत्तिः इति शब्देन्दुशेखरे उच्यते इति। ततः मिश्रयति अन्नम् इत्यस्य खलु अग्रे। श्लक्षणयति वस्त्रं व्याख्यातः निर्मलं करोति इत्यर्थः। श्लक्षणयति वस्त्रमिति निर्मलं करोति इत्यर्थः। लवणयति व्यञ्जनं लवणयुक्तं करोति इत्यर्थः। अत्र तदेव अन्नं वस्त्रं व्यञ्जनम् इत्यादीनाम् अपेक्षा वर्तते। अतः सविशेषणानां वृत्तिर्न वृत्तस्य विशेषणयोगो न इति न्यायाश्रयणेन प्रकृते इत्यस्य न्यायस्य प्रवृत्त्या प्रकृते णिच् न स्यात्। परन्तु तथा न, प्रकृते सापेक्षेभ्योऽपि णिच् भवतु एतदर्थं केषाञ्चन, सर्वेषां न केषाञ्चन मुण्डादीनाम् अत्र ग्रहणं क्रियते इति भावः। एवं खलु। अग्रे किं कथयति इति पश्यामः। लवणयुक्तं करोति इत्यर्थः। अस्तु, हलिकल्योरिति मूले हलिकल्योः अदन्तत्वार्थं नाम पाठः इत्यर्थः। एवं खलु। नाम हलिकल्योः हलि अपि च कलि इत्यनयोः शब्दयोः ग्रहणं मुण्डमिश्र इत्यादि सूत्रे अदन्तत्वनिपातनार्थमस्ति। तस्य च प्रयोजनं विस्तरेण अस्माभिः दृष्टमेव, मूले उक्तमेव। कथयति एवञ्च ताभ्यां सापेक्षाभ्यां णिच्, अनयोः भिन्नं प्रयोजनं सिद्धं खलु, अदन्तत्वनिपातनार्थं भवति। अतः तत्र सापेक्षाभ्यां णिच् न भवति। कथयति तद्ग्रहणस्य अदन्तत्वनिपातनेन चरितार्थत्वात् इति भावः। अदन्तत्वनिपातने चारितार्थ्यम् उभयोः जातं वर्तते। अतः सापेक्षेभ्योऽपि णिच् भवेदेव तत्र भवति तत्र इति नास्ति। एवं खलु। मुण्ड इति माणवकम् इतिवत् नास्ति तत्र।
हलिं गृह्णाति अथवा तत्र महद्धलं हलिः इत्युच्यते तावदेव। हलयति नाम तदेव तत्र तदेव हलिं हलं हलिः वर्तते अपि च कलिः वर्तते हलिकलि तत्र हलिं कलिं वा गृह्णाति इत्येव उक्तं खलु मूले। तथैव नाम तदेव कस्यचित् यथा मुण्डयत् इत्यादिषु माणवकादीनां सापेक्षत्वम् अस्ति तद्वत् तत्र तादृशविवक्षायां सत्यां णिच् न भवति। तत्र हलिं गृह्णाति कलिं गृह्णाति तावदेव एतादृश असापेक्षार्थः एव तत्र पुरस्करणीयः तत्पुरस्कृत्य तत्र णिच् वक्तव्यः इति भावः। तद्ग्रहणस्य अदन्तत्वनिपातनेन चित्तः अस्तु तदुक्तम्। इदानीम् अग्रे सत्यावपाश इति सूत्रविषये काचित् चर्चा क्रियमाणा अस्ति अधुना। कथयति ननु सत्यशब्दात् तत्करोति इत्यादिना एव णिच् सिद्धेः एवं खलु। तत्र तत्करोति तथाचष्टे प्रातिपदिकात् धात्वर्थे बहुलमिष्ठवच्च तत्करोति तथाचष्टे इत्यादिना एव सिद्धे सत्यावपाशरूपवीणा इति सूत्रे सत्यग्रहणं व्यर्थं नाम सत्यग्रहणस्य किं वा प्रयोजनम् इत्यतः आह सत्यस्य आपुगर्थमिति एवं खलु। मूले सत्यस्य आपुगर्थं नाम आपुग इति आगमः अत्र भवतु तस्य आप इति अवशिष्यते। अतः आपुक् सहितस्य अत्र सत्यशब्दस्य ग्रहणं कृतं वर्तते आपुक् विधानाय। अतएव सत्यापु सत्यापि सत्यापयति इति भवति खलु इति भावः। कथयति केषाञ्चित्तु प्रपञ्चार्थं व्याख्याता कथयति पाशादीनाम् इत्यर्थः। केषाञ्चित् नाम सत्यापपाश सत्यापपाश इति सूत्रे पाशादयः ये शब्दाः वर्तन्ते ते तु प्रपञ्चार्थं नाम स्पष्टार्थं स्पष्टतार्थं पठिताः वर्तन्ते। ततः सत्यापयति मूले सत्यं करोति वा सत्यापयति सत्यं करोति आचष्टे वा सत्यापयति एवं खलु। कथयति आपुक् विधिसामर्थ्यान्न टिलोपः एवं खलु। सत्यापु णिच् इष्टवद्भावः सत्यापु इ इदानीं टिलोपः यदि जातः तर्हि किम् अवशिष्टम् नाम आप् आपुक् आपुकः किम् अवशिष्यते आप् इत्येव लुप्तं चेत् विधानस्य प्रयोजनं किं पुनरपि सत्य इत्येव खलु अवशिष्यते। अतः तदेव प्रकृते आपुकविधानसामर्थ्यादेव टिलोपः न भवति इति अवगन्तव्यम्। सम्यक् अग्रे कथयति पाशं विमुञ्चति इत्यादौ प्रातिपदिकाधात्वर्थे इति णिच् इति उच्यते। अयं विचारः पूर्वं विचारितः अस्ति अस्माभिः सत्यापपाश इत्यत्र एव नाम कथम् अर्थभेदः भवति इति। समीचीनं रूपाणि वदामः। तदेव सत्यापि इति जायते धातुः तस्य ण्यन्तस्य सत्यं करोति आचष्टे वा इति इत्येतस्मिन् अर्थे ण्यन्तस्य लटिपरस्मैपदपक्षे सत्यापयति सत्यापयतः सत्यापयन्ति सत्यापयसि सत्यापयत्थः सत्यापयथः सत्यापयामि सत्यापयावः सत्यापयामः आत्मनेपदपक्षे सत्यापयते सत्यापयेते सत्यापयन्ते सत्यापयसे सत्यापयेथे सत्यापयध्वे सत्यापये सत्यापयावहे सत्यापयामहे लिटि
परस्मैपदपक्षे सत्यापयाञ्चकार सत्यापयाञ्चक्रतुः सत्यापयाञ्चक्रुः सत्यापयाञ्चकर्थ सत्यापयाञ्चक्रतुः सत्यापयाञ्चक्र सत्यापयाञ्चकार सत्यापयाञ्चकर सत्यापयाञ्चकृव सत्यापयाञ्चकृम भुविलिटि सत्यापयां बभूव सत्यापयां बभूवतुः सत्यापयां बभूवुः सत्यापयां बभूविध सत्यापयां बभूवतुः सत्यापयां बभूव सत्यापयां बभूव सत्यापयां बभूविव सत्यापयां बभूविम असिरिटि सत्यापयामास सत्यापयामासतुः सत्यापयामासुः सत्यापयामासिथ सत्यापयामासत्तुः सत्यापयामास सत्यापयामास सत्यापयामासिव सत्यापयामासिम ततः आत्मनेपदपक्षे यतोहि णिचश्च इति प्रवर्तते खलु सत्यापयाञ्चक्रे सत्यापयाञ्चक्राते सत्यापयाञ्चक्रिरे सत्यापयाञ्चकृषे सत्यापयाञ्चक्राथे सत्यापयाञ्चकृड्भे सत्यापयाञ्चक्रे सत्यापयाञ्चकृवहे सत्यापयाञ्चकृमहे भूरिटि सत्यापयां बभूव सत्यापयां बभूवतुः सत्यापयां बभूवुः सत्यापयां बभूविध सत्यापयां बभूवतुः सत्यापयां बभूव सत्यापयां बभूव सत्यापयां बभूविव सत्यापयां बभूविम असिरिटि सत्यापयामास सत्यापयामासतुः सत्यापयामासुः सत्यापयामासिथ सत्यापयामासतुः सत्यापयामास सत्यापयामास सत्यापयामासिव सत्यापयामासिम लुटि तत्रापि परस्मैपदपक्षे सत्यापयिता सत्यापयितारौ सत्यापयितारः सत्यापयितास्यै सत्यापयितास्थः सत्यापयितास्था सत्यापयितास्मि सत्यापयितास्वः सत्यापयितास्मः आत्मनेपदपक्षे सत्यापयिता सत्यापयितारौ सत्यापयितारः सत्यापयितासे सत्यापयितासाथे सत्यापयिताद्वे सत्यापयिताहे सत्यापयितास्वहे सत्यापयितास्महे लृटि परस्मैपदपक्षे सत्यापयिष्यति सत्यापयिष्यतः सत्यापयिष्यन्ति सत्यापयिष्यसि सत्यापयिष्यथः सत्यापयिष्यथ सत्यापयिष्यामि सत्यापयिष्यावः सत्यापयिष्यामः आत्मनेपदपक्षे सत्यापयिष्यते सत्यापयिष्येते सत्यापयिष्यन्ते सत्यापयिष्यसे सत्यापयिष्येथे सत्यापयिष्यध्वे सत्यापयिष्ये सत्यापयिष्यावहे सत्यापयिष्यामहे लोटि परस्मैपदपक्षे सत्यापयतु सत्यापयतात् सत्यापयतां सत्यापयन्तु सत्यापय सत्यापयतात् सत्यापयतं सत्यापयत सत्यापयानि सत्यापयाव सत्यापयाम आत्मनेपदपक्षे सत्यापयतां सत्यापयेतां सत्यापयन्तां सत्यापयस्व सत्यापयेतां सत्यापयध्वं सत्यापयै सत्यापयावहै सत्यापयामहै ततः लङि परस्मैपदपक्षे असत्यापयत् असत्यापयताम् असत्यापयन् असत्यापयः असत्यापयतम् असत्यापयत असत्यापयम् असत्यापयाव असत्यापयाम ततः आत्मनेपदपक्षे असत्यापयत असत्यापयेताम् असत्यापयन्त असत्यापयथाः असत्यापयेथाम् असत्यापयध्वम् असत्यापये असत्यापयावहि असत्यापयामहि विधिलिङ्गे परस्मैपदपक्षे सत्यापयेत् सत्यापयेयातां सत्यापयेत् सत्यापयेतां सत्यापयेयुः सत्यापयेः सत्यापयेतं सत्यापयेत सत्यापयेयं सत्यापयेव सत्यापयेम आत्मनेपदपक्षे सत्यापयेत सत्यापयेयातां सत्यापयेरन् सत्यापयेथाः सत्यापयेयाथां सत्यापयेध्वं सत्यापयेय सत्यापयेवहि सत्यापयेमहि आशीलिङ्गि परस्मैपदपक्षे तत्र सत्यापय्यात् सत्यापय्यास्तां सत्यापय्यासुः सत्यापय्याः सत्यापय्यास्तं सत्यापय्यास्त सत्यापय्यासं सत्यापय्यास्व सत्यापय्यास्म आत्मनेपदपक्षे सत्यापयिषीष्ट सत्यापयिषीयास्तां सत्यापयिषीरन् सत्यापयिषीष्ठाः सत्यापयिषीयास्थां सत्यापयिषीध्वं सत्यापयिषीय सत्यापयिषीवहि सत्यापयिषीमहि
लुङि परस्मैपदपक्षे तत्र अससत्यापत् अससत्यापताम् अससत्यापन् अससत्यापः अससत्यापतम् अससत्यापत अससत्यापम् अससत्यापाव अससत्यापाम आत्मनेपदपक्षे अससत्यापता अससत्यापेताम् अससत्यापन्त अससत्यापथाः अससत्यापेताम् अससत्यापध्वम् अससत्यापे अससत्यापावहि अससत्यापामहि लृङि परस्मैपदपक्षे असत्यापयिष्यत् असत्यापयिष्यताम् असत्यापयिष्यन् असत्यापयिष्यः असत्यापयिष्यतम् असत्यापयिष्यत असत्यापयिष्यम् असत्यापयिष्याव असत्यापयिष्याम आत्मनेपदपक्षे असत्यापयिष्यत असत्यापयिष्येताम् असत्यापयिष्यन्त असत्यापयिष्यथाः असत्यापयिष्येथाम् असत्यापयिष्यध्वम् असत्यापयिष्ये असत्यापयिष्यावहि असत्यापयिष्यामहि इति इमानि रूपाणि भवन्ति। ततः अग्रे प्रकृते वार्तिकम् एकं वर्तते एवं मूले पश्यामः। अर्थवेदयोरप्यापुगवक्तव्यः अर्थवेदयोरप्यापुगवक्तव्यः एवं खलु। यद्यपि अर्थशब्दः वेदशब्दो वा सत्यापपाशिति सूत्रे नास्ति, तथापि पृथक्तया इदमुच्यते। कोऽर्थः नाम अर्थ अपि च वेद इति यौ शब्दौ ताभ्यां णिचि परतः आपुगागमः वक्तव्यः। सत्यापपाश इत्यत्र एव अयं धातुः पठ्यते। अर्थं करोति इत्येतस्मिन् अर्थे अर्थापयति इति। अतः तत्र रूपाणि वदामः। लटि व्याख्यात्र उक्तं खलु एकं रूपम् अर्थापयति वेदापयति। अतः अत्र रूपाणि आदौ वदामः, ततः परम् अग्रे पश्यामः कः विचारः मूले अस्ति इति। लटि परस्मैपदपक्षे अर्थापयति अर्थापयतः अर्थापयन्ति अर्थापयसि अर्थापयत्थः अर्थापयत अर्थापयथ अर्थापयामि अर्थापयावः अर्थापयामः आत्मनेपदपक्षे अर्थापयते अर्थापयेते अर्थापयन्ते अर्थापयसे अर्थापयेथे अर्थापयध्वे अर्थापये अर्थापयावहे अर्थापयामहे लिटि परस्मैपदपक्षे अर्थापयाञ्चकार अर्थापयाञ्चक्रतुः अर्थापयाञ्चक्रुः अर्थापयाञ्चकर्थ अर्थापयाञ्चक्रतुः अर्थापयाञ्चक्र अर्थापयाञ्चकार अर्थापयाञ्चक्रव अर्थापयाञ्चकृम अर्थापयाञ्चकर इत्यपि उत्तमपुरुषस्य एकवचने। भुविलिटि अर्थापयां बभूव अर्थापयां बभूवतुः अर्थापयां बभूवुः अर्थापयां बभूविथ अर्थापयां बभूवतुः अर्थापयां बभूव अर्थापयां बभूव अर्थापयां बभूविव अर्थापयां बभूविम असिलिटि अर्थापयामास अर्थापयामासतुः अर्थापयामासुः अर्थापयामासिथ अर्थापयामासतुः अर्थापयामास अर्थापयामास अर्थापयामासिव अर्थापयामासिम आत्मनेपदपक्षे अर्थापयाञ्चक्रे अर्थापयाञ्चक्राते अर्थापयाञ्चक्रिरे अर्थापयाञ्चकृषे अर्थापयाञ्चक्राथे अर्थापयाञ्चकृढ्ढे अर्थापयाञ्चक्रे अर्थापयाञ्चकृवहे अर्थापयाञ्चकृमहे भूरि एवं लिटि सम्पन्नानि। अधुना लुटि अर्थापयिता अर्थापयितारो अर्थापयितारः अर्थापयितासि अर्थापयितास्थः अर्थापयितास्थ अर्थापयितास्मि अर्थापयितास्वः अर्थापयितास्मः आत्मनेपदपक्षे अर्थापयिता अर्थापयितारो अर्थापयितारः अर्थापयितासे अर्थापयितासाथे अर्थापयिताद्वे अर्थापयिताहे अर्थापयितास्वहे अर्थापयितास्महे। ततः लृटि तत्रापि परस्मैपदपक्षे अर्थापयिष्यति अर्थापयिष्यतः अर्थापयिष्यन्ति अर्थापयिष्यसि अर्थापयिष्यत्थः अर्थापयिष्यथ अर्थापयिष्यामि अर्थापयिष्यावः अर्थापयिष्यामः आत्मनेपदपक्षे अर्थापयिष्यते अर्थापयिष्येते अर्थापयिष्यन्ते अर्थापयिष्यसे अर्थापयिष्येथे अर्थापयिष्यध्वे
अर्थापयिष्ये अर्थापयिष्यावहे अर्थापयिष्यामहे लोटि परस्मैपदपक्षे अर्थापयतु अर्थापयतात् अर्थापयताम् अर्थापयन्तु अर्थापय अर्थापयतात् अर्थापयतम् अर्थापयता अर्थापयानि अर्थापयावः अर्थापयाव अर्थापयाम आत्मनेपदपक्षे अर्थापयताम् अर्थापयेताम् अर्थापयन्ताम् अर्थापयस्व अर्थापयेथाम् अर्थापयध्वम् अर्थापयै अर्थापयावहै अर्थापयामहे लङि परस्मैपदपक्षे आर्थापयत् आर्थापयताम् आर्थापयन् आडुजादिनाम् आटश्चति स्मर्तव्यम् आर्थापयः आर्थापयेतम् आर्थापय नैव आर्थापयः आर्थापयतम् आर्थापयत इति मध्यमपुरुषः उत्तमपुरुषे आर्थापयम् आर्थापयाव आर्थापयाम आत्मनेपदपक्षे आर्थापयता आर्थापयेताम् आर्थापयन्त आर्थापयथाः आर्थापयेथाम् आर्थापयध्वम् आर्थापये आर्थापयावहि आर्थापयामि विधिलिङ्गि परस्मैपदपक्षे अर्थापयेत् अर्थापयेताम् अर्थापयेयुः अर्थापयेः अर्थापयेतम् अर्थापयेत अर्थापयेयम् अर्थापयेव अर्थापयेम आत्मनेपदपक्षे अर्थापयेत अर्थापयेयाताम् अर्थापयेरन् अर्थापयेथाः अर्थापयेयाथाम् अर्थापयेध्वम् अर्थापयेय अर्थापयेवहि अर्थापयेमहि ततः आशीलिङ्गि परस्मैपदपक्षे अर्थापय्यात् अर्थापय्यास्ताम् अर्थापय्यासुः अर्थापय्याः अर्थापय्यास्तम् अर्थापय्यास्ता अर्थापय्यासम् अर्थापय्यास्व अर्थापय्यास्म ततः आत्मनेपदपक्षे अर्थापयिषीष्ट अर्थापयिषीयास्ताम् अर्थापयिषीरन् अर्थापयिषीष्ठाः अर्थापयिषीयास्ताम् अर्थापयिषीढ्वम् अर्थापयिषीय अर्थापयिषीवहि अर्थापयिषीमहि ततः लुङि तद् द्वित्वादिकं कृत्वा अभ्यासादिकं कार्यं विधाय आतीर्थिपत् आर्थीतिपताम् आतीर्थिपताम् आतीर्थिपन् आतीर्थिपः आतीर्थिपतम् आतीर्थिपत आतीर्थिपम् आतीर्थिपाव आतीर्थिपाम इति परस्मैपदपक्षे आत्मनेपदपक्षे आतीर्थिपत आतीर्थिपेताम् आतीर्थिपन्त आतीर्थिपथाः आतीर्थिपेथाम् आतीर्थिपध्वम् आतीर्थिपे आतीर्थिपावहि आतीर्थिपामहि लृङि परस्मैपदपक्षे आर्थापयिष्यत् आर्थापयिष्यताम् आर्थापयिष्यन् आर्थापयिष्यः आर्थापयिष्यतम् आर्थापयिष्यत आर्थापयिष्यम् आर्थापयिष्याव आर्थापयिष्याम आत्मनेपदपक्षे आर्थापयिष्यत आर्थापयिष्येताम् आर्थापयिष्यन्त आर्थापयिष्यथाः आर्थापयिष्येथाम् आर्थापयिष्यध्वम् आर्थापयिष्ये आर्थापयिष्यावहि आर्थापयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति ततः अग्रे वेदशब्दः अपि वार्तिके पठितः खलु अतः तस्य वेदापयति इति कथयति रूपाणि वदामः नाम आपुकागमः वार्तिकद्वारा भवति वेदापि इति जायते अतः तत्र लटि परस्मैपदपक्षे वेदापयति वेदापयतः वेदापयन्ति वेदापयसि वेदापयत्थः वेदापयथ वेदापयामि वेदापयावः वेदापयामः आत्मनेपदपक्षे लटि वेदापयते वेदापयेते वेदापयन्ते वेदापयसे वेदापयेथे वेदापयद्वे वेदापये वेदापयावहे वेदापयामहे ततः लिटि परस्मैपदपक्षे वेदापयाञ्चकार वेदापयाञ्चक्रतुः वेदापयाञ्चक्रुः वेदापयाञ्चकर्थ वेदापयाञ्चकृतुः वेदापयाञ्चक्र
वेदापयाञ्चकार वेदापयाञ्चक्र वेदापयाञ्चकृप वेदापयाञ्चकृम भुविलिटि वेदापयां बभूव वेदापयां बभूवतुः वेदापयां बभूवुः वेदापयां बभूविथ वेदापयां बभूवथुः वेदापयां बभूव वेदापयां बभूव वेदापयां बभूविव वेदापयां बभूविम असिलिटि वेदापयामास वेदापयामासतुः वेदापयामासुः वेदापयामासिथ वेदापयामासतुः वेदापयामास वेदापयामास वेदापयामासिव वेदापयामासिम आत्मनेपदपक्षे वेदापयाञ्चक्रे वेदापयाञ्चक्राते वेदापयाञ्चक्रिरे वेदापयाञ्चकृषे वेदापयाञ्चक्राथे वेदापयाञ्चकृड्वे वेदापयाञ्चक्रे वेदापयाञ्चकृवहे वेदापयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे वेदापयिता वेदापयितारौ वेदापयितारः वेदापयितासि वेदापयितास्थः वेदापयितास्था वेदापयितास्मि वेदापयितास्वः वेदापयितास्मः आत्मनेपदपक्षे वेदापयिता वेदापयितारौ वेदापयितारः वेदापयितासे वेदापयितासाथे वेदापयिताद्वे वेदापयिताहे वेदापयितास्वहे वेदापयितास्महे ततः लृडि परस्मैपदपक्षे वेदापयिष्यति वेदापयिष्यतः वेदापयिष्यन्ति वेदापयिष्यसि वेदापयिष्यत्थः वेदापयिष्यथ वेदापयिष्यामि वेदापयिष्यावः वेदापयिष्यामः आत्मनेपदपक्षे वेदापयिष्यते वेदापयिष्येते वेदापयिष्यन्ते वेदापयिष्यसे वेदापयिष्येथे वेदापयिष्यद्वे वेदापयिष्ये वेदापयिष्यावहे वेदापयिष्यामहे लोटि परस्मैपदपक्षे वेदापयतु वेदापयतात् वेदापयतां वेदापयन्तु वेदापय वेदापयतात् वेदापयतं वेदापयत वेदापयानि वेदापयाव वेदापयम आत्मनेपदपक्षे वेदापयतां वेदापयेतां वेदापयन्तां वेदापयस्व वेदापयेथां वेदापयध्वं वेदापयै वेदापयावहै वेदापयामहै लङि परस्मैपदपक्षे अवेदापयत् अवेदापयताम् अवेदापयन् अवेदापयः अवेदापयतम् अवेदापयत अवेदापयम् अवेदापयाव अवेदापयामः आत्मनेपदपक्षे अवेदापयत अवेदापयेताम् अवेदापयन्त अवेदापयथाः अवेदापयेथाम् अवेदापयध्वम् अवेदापये अवेदापयावहि अवेदापयामहि विधिलिङि परस्मैपदपक्षे वेदापयेत् वेदापयेतां वेदापयेयुः वेदापयेः वेदापयेतं वेदापयेत वेदापयेयं वेदापयेव वेदापयेम आत्मनेपदपक्षे वेदापयेत वेदापयेयातां वेदापयेरन् वेदापयेथाः वेदापयेयाथां वेदापयेध्वं वेदापयेय वेदापयेवहि वेदापयेमहि आशीलिङि परस्मैपदपक्षे वेदापय्यात् वेदापय्यास्तां वेदापय्यासुः वेदापय्याः वेदापय्यास्तं वेदापय्यास्त वेदापय्यासं वेदापय्यास्व वेदापय्यास्म आत्मनेपदपक्षे वेदापयिषीष्ट वेदापयिषीयास्तां वेदापयिषीरन् वेदापयिषीष्ठाः वेदापयिषीयास्थां वेदापयिषीढ्वं वेदापयिषीय वेदापयिषीवहि वेदापयिषीमहि लुङि परस्मैपदपक्षे अविवेदयत् अविवेदपत् अविवेदपताम् अविवेदपन् अविवेदपाः अविवेदपः अविवेदपतम् अविवेदपत अविवेदपम् अविवेदपाव अविवेदपाम आत्मनेपदपक्षे अविवेदपता अविवेदपेताम् अविवेदपन्त अविवेदपथाः अविवेदपेताम् अविवेदपध्वम् अविवेदपे अविवेदा अविवेदा अविवेदपे अविवेदा अविवेदपे अविवेदा कथं द्विवचने अविवेदपावहि अविवेदपामहि एवं खलु अथवा एवम् अविवेदपावहि अविवेदपामहि यदि असङ्गतं मया उक्तं स्यात् तर्हि कृपया परिष्कुर्वन्तु भवन्तः लृङि परस्मैपदपक्षे अवेदापयिष्यत् अवेदापयिष्यताम् अवेदापयिष्यन् अवेदापयिष्यः अवेदापयिष्यतम् अवेदापयिष्यत अवेदापयिष्यम् अवेदापयिष्याव अवेदापयिष्याम आत्मनेपदपक्षे
अवेदापयिष्यत अवेदापयिष्येताम् अवेदापयिष्यन्त अवेदापयिष्यथाः अवेदापयिष्येथाम् अवेदापयिष्यध्वम् अवेदापयिष्ये अवेदापयिष्यावहे अवेदापयिष्यावहि अवेदापयिष्यामहि इमानि रूपाणि भवन्ति। अग्रे कथयति पाशं विमुञ्चति विपाशयति सत्यापपाशरूपवीणा इति तत्र पाशशब्दस्य नाम सूत्रे सत्याप एतदनन्तरं पाश इति शब्दविषये अधुना कथयन्नस्ति। पूर्वं सत्याप इत्यत्र आपुकः प्रसङ्गः, अतः आपुकप्रसङ्गे इतोपि शब्दद्वयं वार्तिककारेण यत् सङ्कलितं यदुक्तं तस्यापि अत्र सङ्कलनं कृत्वा अग्रे अधुना सूत्रे विद्यमानम् अग्रिमं शब्दमादाय रूपं कथयन्नस्ति। पाशं विमुञ्चति विपाशयति। यदि पाशं वि उपसर्गः यदि न स्थाप्यते तर्हि तु पाशयति इति स्यात्, अर्थभेदस्तु स्यात्। सम्यक्। तत्र लटि परस्मैपदपक्षे विपाशयति विपाशयतः विपाशयन्ति विपाशयसि विपाशयत्थः विपाशयथ विपाशयामि विपाशयावः विपाशयामः। आत्मनेपदपक्षे विपाशयते विपाशयेते विपाशयन्ते विपाशयसे विपाशयेथे विपाशयध्वे विपाशये विपाशयावहे विपाशयामहे। लिटि परस्मैपदपक्षे विपाशयाञ्चकार विपाशयाञ्चक्रतुः विपाशयाञ्चक्रुः विपाशयाञ्चकर्थ विपाशयाञ्चक्रतुः विपाशयाञ्चक्र विपाशयाञ्चकार विपाशयाञ्चक्र विपाशयाञ्चकृ विपाशयाञ्चकृम। भुविलिटि विपाशयां बभूव विपाशयां बभूवतुः विपाशयां बभूवुः विपाशयां बभूविथ विपाशयां बभूवथुः विपाशयां बभूव विपाशयां बभूव विपाशयां बभूविव विपाशयां बभूविम। असिलिटि विपाशयामास विपाशयामासतुः विपाशयामासुः विपाशयामासिथ विपाशयामासथुः विपाशयामास विपाशयामास विपाशयामासिव विपाशयामासिम। ततः आत्मनेपदपक्षे विपाशयाञ्चक्रे विपाशयाञ्चक्राथे विपाशयाञ्चक्रिरे विपाशयाञ्चकृषे विपाशयाञ्चक्राथे विपाशयाञ्चकृढ्वे विपाशयाञ्चक्रे विपाशयाञ्चक्रिवहे विपाशयाञ्चक्रिमहे। ततः अग्रे लुटि तत्रापि परस्मैपदपक्षे विपाशयिता विपाशयितारौ विपाशयितारः विपाशयितासि विपाशयितास्थः विपाशयितास्थ विपाशयितास्मि विपाशयितास्वः विपाशयितास्मः। आत्मनेपदपक्षे विपाशयिता विपाशयितारौ विपाशयितारः विपाशयितासे विपाशयितासाथे विपाशयिताध्वे विपाशयिताहे विपाशयितास्वहे विपाशयितास्महे। ततः लृटि परस्मैपदपक्षे विपाशयिष्यति विपाशयिष्यतः विपाशयिष्यन्ति विपाशयिष्यसि विपाशयिष्यत्थः विपाशयिष्यथ विपाशयिष्यामि विपाशयिष्यावः विपाशयिष्यामः। आत्मनेपदपक्षे विपाशयिष्यते विपाशयिष्येते विपाशयिष्यन्ते विपाशयिष्यसे विपाशयिष्येथे विपाशयिष्यध्वे विपाशयिष्ये विपाशयिष्यावहे विपाशयिष्यामहे। लोटि परस्मैपदपक्षे विपाशयतु विपाशयतात् विपाशयतां विपाशयन्तु विपाशय विपाशयतात् विपाशयतं विपाशयत विपाशयानि विपाशयाव विपाशयाम। आत्मनेपदपक्षे विपाशयतां विपाशयेतां विपाशयन्तां विपाशयस्व विपाशयेतां विपाशयध्वं विपाशयै विपाशयावहै विपाशयामहै। लङि परस्मैपदपक्षे व्यपाशयत् व्यपाशयेतां व्यपाशयत् व्यपाशयतां व्यपाशयन् व्यपाशयः व्यपाशयतं व्यपाशयत व्यपाशयं व्यपाशयाव व्यपाशयाम। आत्मनेपदपक्षे व्यपाशयता व्यपाशयेतां व्यपाशयन्त व्यपाशयथाः व्यपाशयेथां व्यपाशयध्वं व्यपाशये व्यपाशयावहि व्यपाशयामहि। विधिलिङ्गि परस्मैपदपक्षे विपाशयेत् विपाशयेयातां विपाशयेत् विपाशयेतां विपाशयेयुः विपाशयेः विपाशयेतं विपाशयेत
विपाशयेयं विपाशयेव विपाशयेम आत्मनेपदपक्षे विपाशयेत विपाशयेयातां विपाशयेरन् विपाशयेथाः विपाशयेयाथां विपाशयेध्वं विपाशयेय विपाशयेवहि विपाशयेमहि। तत्र आश्रीलिङ्गे परस्मैपदपक्षे विपाश्यात् विपाश्यास्तां विपाश्यासुः विपाश्याः विपाश्यास्तं विपाश्यास्त विपाश्यासं विपाश्यास्व विपाश्यास्म। ततः आत्मनेपदपक्षे विपाशयीषीष्ट विपाशयीषीयास्तां विपाशयीषीरन् विपाशयीषीष्ठाः विपाशयीषीयास्थां विपाशयीषीढ्वं विपाशयीषीय विपाशयीषीवहि विपाशयीषीमहि। समीचीनम्। ततः लुङि व्यपिपाशत् व्यपिपाशतां व्यपिपाशन् व्यपिपाशः व्यपिपाशतं व्यपिपाशत व्यपिपाशं व्यपिपाशाव व्यपिपाशाम। आत्मनेपदपक्षे व्यपिपाशता व्यपिपाशेतां व्यपिपाशन्त व्यपिपाशथाः व्यपिपाशेतां व्यपिपाशध्वं व्यपिपाशे व्यपिपाशावहि व्यपिपाशामहि। लृङि परस्मैपदपक्षे व्यपाशयिष्यत् व्यपाशयिष्यतां व्यपाशयिष्यन् व्यपाशयिष्यः व्यपाशयिष्यतं व्यपाशयिष्यत व्यपाशयिष्यं व्यपाशयिष्याव व्यपाशयिष्याम। आत्मनेपदपक्षे व्यपाशयि व्यपाशयि एवं व्यपाशयिष्यत् व्यपाशयिष्यत व्यपाशयिष्येतां व्यपाशयिष्यन्त व्यपाशयिष्यथाः व्यपाशयिष्येथां व्यपाशयिष्यध्वं व्यपाशयिष्ये व्यपाशयिष्यावहि व्यपाशयिष्यामहि। समीचीनम्। अग्रे रूपशब्दः अस्ति, तस्य उदाहरणं मूले कथयति। रूपं पश्यति इति रूपयति, नाम तदेव प्रातिपदिकात् धात्वर्थे अनेन सत्यापपाशरूपेण इति इत्यनेन एव णिच् वक्तव्यः, यतः तस्मिन् सूत्रे एव अयं शब्दः प्रविष्टः अस्ति। अपि च रूपं पश्यति, पश्यार्थस्तु दर्शनार्थस्तु प्रकृते तत्र नाम तत्करोति तदा चष्टे इति तत्र एतादृशाः अर्थाः तत्र अन्तर्भवन्ति इति पूर्वं सत्यापपाश इत्यत्र अस्माभिः चर्चितं खलु। नाम स्वार्थे नास्ति अयं णिच् इति भावः। आं चुरादिभ्यः उक्तः णिच् तु स्वार्थे इति तत्सर्वं पूर्वमेव प्रतिपाद्य आगताः स्मः। रूपं पश्यति रूपयति, रूपाणि वदामः। तत्र लटि परस्मैपदपक्षे रूपयति रूपयतः रूपयन्ति रूपयसि रूपयत्थः रूपयथ रूपयामि रूपयावः रूपयामः। आत्मनेपदपक्षे रूपयते रूपयते रूपयन्ते रूपयसे रूपयते रूपयध्वे रूपये रूपयावहे रूपयामहे। लिटि परस्मैपदपक्षे रूपयाञ्चकार रूपयाञ्चक्रतुः रूपयाञ्चक्रुः रूपयाञ्चकर्थ रूपयाञ्चक्रतुः रूपयाञ्चक्र रूपयाञ्चकार रूपयाञ्चकर रूपयाञ्चकृभ रूपयाञ्चकृम। भुविलिटि रूपयां बभूव रूपयां बभूवतुः रूपयां बभूवुः रूपयां बभूविध रूपयां बभूवतुः रूपयां बभूव रूपयां बभूव रूपयां बभूविव रूपयां बभूविम। असिलिटि रूपयामास रूपयामासतुः रूपयामासुः रूपयामासिथ रूपयामासतुः रूपयामास रूपयामास रूपयामासिव रूपयामासिम। ग्रीन्लिटि ग्रीन्लिटि आत्मनेपदपक्षे रूपयाञ्चक्रे रूपयाञ्चक्राते रूपयाञ्चक्रिरे रूपयाञ्चक्रिषे रूपयाञ्चक्राथे रूपयाञ्चक्रिड्वे रूपयाञ्चक्रे रूपयाञ्चक्रिवहे रूपयाञ्चक्रिमहे। समीचीनम्। ततः लुटि परस्मैपदपक्षे रूपयिता रूपयितारो रूपयितारः रूपयितासि रूपयितास्थः रूपयितास्थ रूपयितास्मि रूपयितास्वः रूपयितास्मः। आत्मनेपदपक्षे रूपयिता रूपयितारो रूपयितारः रूपयितासे रूपयितासाथे रूपयिताध्वे रूपयिताहे रूपयितास्वहे रूपयितास्महे। लृडि परस्मैपदपक्षे रूपयिष्यति रूपयिष्यतः रूपयिष्यन्ति रूपयिष्यसि रूपयिष्यत्थः रूपयिष्यथ रूपयिष्यामि रूपयिष्यावः रूपयिष्यामः। आत्मनेपदपक्षे रूपयिष्यते रूपयिष्येते रूपयिष्यन्ते रूपयिष्यसे रूपयिष्येथे रूपयिष्यध्वे
रूपयिष्ये रूपयिष्यावहे रूपयिष्यामहे लोटि परस्मैपदपक्षे रूपयतु रूपयतात् रूपयतां रूपयन्तु रूपय रूपयतात् रूपयतं रूपयत रूपयाणि रूपयाव रूपयाम आत्मनेपदपक्षे रूपयतां रूपयेतां रूपयन्तां रूपयस्व रूपयेथां रूपयध्वं रूपयै रूपयावहै रूपयामहै ततः लङि परस्मैपदपक्षे अरूपयत् अरूपयताम् अरूपयन् अरूपयः अरूपयतम् अरूपयता अरूपयम् अरूपयाव अरूपयाम आत्मनेपदपक्षे अरूपयता अरूपयेताम् अरूपयन्ता अरूपयथाः अरूपयेथाम् अरूपयध्वम् अरूपयै अरूपये अरूपयावहि अरूपयामहि विधिलिङ्गे परस्मैपदपक्षे रूपयेत् रूपयेतां रूपयेयुः रूपयेः रूपयेतं रूपयेत रूपयेयं रूपयेव रूपयेम आत्मनेपदपक्षे रूपयेत रूपयेयातां रूपयेरं रूपयेथाः रूपयेयाथां रूपयेध्वं रूपयेय रूपयेवहि रूपयेमहि आश्रीलिङ्गे परस्मैपदपक्षे रूप्यात् रूप्यास्तां रूप्यासुः रूप्याः रूप्यास्तं रूप्यास्त रूप्यासं रूप्यास्व रूप्यास्म आत्मनेपदपक्षे रूपयीषीष्टरूपयीषीयास्तां रूपयीषीरन् रूपयीषीष्ठाः रूपयीषीयास्थां रूपयीषीध्वं रूपयीषीय रूपयीषीवहि रूपयीषीमहि ततः लङि परस्मैपदपक्षे अरुरूपत् अरुरूपताम् अरुरूपन् अरुरूपः अरुरूपतम् अरुरूपत अरुरूपम् अरुरूपाव अरुरूपाम आत्मनेपदपक्षे अरुरूपता अरुरूपेताम् अरुरूपन्त अरुरूपथाः अरुरूपेथाम् अरुरूपध्वम् अरुरूपे अरुरूपावहि अरुरूपामहि विधिलिङ्गे क्षन्तव्य लृङि परस्मैपदपक्षे अरूपयिष्यत् अरूपयिष्यताम् अरूपयिष्यन् अरूपयिष्यः अरूपयिष्यतम् अरूपयिष्यत अरूपयिष्यम् अरूपयिष्याव अरूपयिष्याम आत्मनेपदपक्षे अरूपयिष्यत अरूपयिष्येताम् अरूपयिष्यन्त अरूपयिष्यथाः अरूपयिष्येथाम् अरूपयिष्यध्वम् अरूपयिष्ये अरूपयिष्यावहि अरूपयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति अग्रे तत्र मूले वीणया उपगायति यतोहि सत्यापपाशरूपवीणा वीणाशब्दः अस्ति खलु अग्रे कथ्यते वीणया उपगायति इति उपवीणयति इति धातुः नाम उप वीणि अत्र धातुः सिद्धः भवति तिलोपः भवति वीणा इत्यत्र आकारः गच्छति वीणि इति जायते उपवीणि इति धातुः भवति अस्य लटि परस्मैपदपक्षे उपवीणयति उपवीणयति उपवीणयतः उपवीणयन्ति उपवीणयसि उपवीणयथः उपवीणयथ उपवीणयामि उपवीणयावः उपवीणयामः अर्थसङ्गत्यै उप इति उपसर्गः अत्र गृहीतः आत्मनेपदपक्षे उपवीणयते उपवीणयेते उपवीणयन्ते उपवीणयसे उपवीणयेथे उपवीणयध्वे उपवीणये उपवीणयावहे उपवीणयामहे लिटि तत्रापि क्रीलिटि परस्मैपदपक्षे उपवीणयाञ्चकार उपवीणयाञ्चक्रतुः उपवीणयाञ्चक्रुः उपवीणयाञ्चकर्थ उपवीणयाञ्चक्रतुः उपवीणयाञ्चक्र उपवीणयाञ्चकार उपवीणयाञ्चकर उपवीणयाञ्चकृप उपवीणयाञ्चकृम ततः भूलिटि उपवीणयां बभूव उपवीणयां बभूवतुः उपवीणयां बभूवुः उपवीणयां बभूविथ उपवीणयां बभूवथुः उपवीणयां बभूव उपवीणयां बभूव उपवीणयां बभूविव उपवीणयां बभूविम असिलिटि उपवीणयामास उपवीणयामासतुः उपवीणयामासुः उपवीणयामासिथ उपवीणयामासथुः उपवीणयामास उपवीणयामास उपवीणयामासिव उपवीणयामासिम ततः क्रीलिटि उपवीणयाञ्चक्रे उपवीणयाञ्चक्राते क्षन्तव्यः आत्मनेपदपक्षे क्रीलिटि उपवीणयाञ्चक्रे उपवीणयाञ्चक्राते उपवीणयाञ्चक्रिरे उपवीणयाञ्चकृषे उपवीणयाञ्चक्राथे उपवीणयाञ्चकृड्वे उपवीणयाञ्चक्रे उपवीणयाञ्चकृवहे उपवीणयाञ्चकृमहे समीचीनं ततः अग्रे
भुवि क्रीं लिटि तु आत्मनेपदपक्षे अपि परस्मैपदवद् एव रूपाणि भवन्ति इति वयं जानीमः। अस्तु, लुटि परस्मैपदपक्षे उपवीणयिता उपवीणयितारौ उपवीणयितारः उपवीणयितासि उपवीणयितास्थः उपवीणयितास्थः उपवीणयितास्मि उपवीणयितास्वः उपवीणयितास्मः। आत्मनेपदपक्षे उपवीणयिता उपवीणयितारौ उपवीणयितारः उपवीणयितासे उपवीणयितासाथे उपवीणयिताद्वये उपवीणयिताहे उपवीणयितास्वहे उपवीणयितास्महे। लृटि परस्मैपदपक्षे उपवीणयिष्यति उपवीणयिष्यतः उपवीणयिष्यन्ति उपवीणयिष्यसि उपवीणयिष्यथः उपवीणयिष्यथ उपवीणयिष्यामि उपवीणयिष्यावः उपवीणयिष्यामः। आत्मनेपदपक्षे उपवीणयिष्यते उपवीणयिष्येते उपवीणयिष्यन्ते उपवीणयिष्यसे उपवीणयिष्येथे उपवीणयिष्यद्वे उपवीणयिष्ये उपवीणयिष्यावहे उपवीणयिष्यामहे। लोटि परस्मैपदपक्षे उपवीणयतु उपवीणयतात् उपवीणयताम् उपवीणयन्तु उपवीणय उपवीणयतात् उपवीणयतम् उपवीणयत उपवीणयानि उपवीणयाव उपवीणयामः। आत्मनेपदपक्षे उपवीणयताम् उपवीणयेताम् उपवीणयन्ताम् उपवीणयस्व उपवीणयेथाम् उपवीणयध्वम् उपवीणयै उपवीणयावहै उपवीणयामहि। लङि परस्मैपदपक्षे उपावीणयत् उपावीणयत्ताम् उपावीणयन् उपावीणयः उपावीणयः एवम् उपावीणयः उपावीणयतम् उपावीणयत उपावीणयम् उपावीणयाव उपावीणयाम। आत्मनेपदपक्षे उपावीणयता उपावीणयेताम् उपावीणयन्ता उपावीणयत्थाः उपावीणयेथाम् उपावीणयध्वम् उपावीणये उपावीणयावहि उपावीणयामहि। विधिलिङ्गि परस्मैपदपक्षे उपवीणयेत् उपवीणयेया उपवीणयेत् उपवीणयेतम् पुनः वदामि उपवीणयेत् उपवीणयेताम् उपवीणयेयुः उपवीणयेः उपवीणयेतम् उपवीणयेत उपवीणयेयम् उपवीणयेव उपवीणयेम। आत्मनेपदपक्षे उपवीणयेता उपवीणयेयाताम् उपवीणयेरन् उपवीणयेथाः उपवीणयेयाथाम् उपवीणयेध्वम् उपवीणयेय उपवीणयेवहि उपवीणयेमहि। आशीलिङ्गि परस्मैपदपक्षे उपवीण्यात् उपवीण्यास्ताम् उपवीण्यासुः उपवीण्याः उपवीण्यास्तम् उपवीण्यास्त उपवीण्यासम् उपवीण्यास्व उपवीण्यास्म। आत्मनेपदपक्षे उपवीणयिषीष्ट उपवीणयिषीयास्ताम् उपवीणयिषीरन् उपवीणयिषीष्ठाः उपवीणयिषीयास्थाम् उपवीणयिषीढ्वम् उपवीणयिषीय उपवीणयिषीवहि उपवीणयिषीमहि। ततः लुङि परस्मैपदपक्षे उपाविवीणत् उपाविवीणताम् उपाविवीणन् उपाविवीणः उपाविवीणतम् उपाविवीणत उपाविवीणम् उपाविवीणाव उपाविवीणम्। आत्मनेपदपक्षे उपाविवीणता उपाविवीणेताम् उपाविवीणन्त उपाविवीणथाः उपाविवीणेथाम् उपाविवीणध्वम् उपाविवीणे उपाविवीणावहि उपाविवीणामहि। ततः लृङि परस्मैपदपक्षे उपावीणयिष्यत् उपावीणयिष्यताम् उपावीणयिष्यन् उपावीणयिष्यः उपावीणयिष्यतम् उपावीणयिष्यत उपावीणयिष्यम् उपावीणयिष्याव उपावीणयिष्याम। आत्मनेपदपक्षे उपावीणयिष्यता उपावीणयिष्येताम् उपावीणयिष्यन्त उपावीणयिष्यथाः उपावीणयिष्येथाम् उपावीणयिष्यध्वम् उपावीणयिष्ये उपावीणयिष्यावहि उपावीणयिष्यामहि इति इमानि रूपाणि अत्र लृङ् लकारे भवन्ति। सत्यापपाशरूपवीणा इति सूत्रं यदि पश्यामः तर्हि अग्रिमः शब्दः वीणा इति शब्दोत्तरम् अग्रिमः शब्दः तत्र दृश्यते तूलशब्दः। तच्छब्दविषये मूले किमुच्यमानं वर्तते तं विचारमादाय अस्य तस्यापि रूपाणि वयम् अग्रिमे पाठे वदिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां
पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च नाम तिङन्ते नाम धातुप्रकरणस्य अस्य अस्माकं क्रमे एष सप्तदशः पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।